శ్రీహరిహరుత అష్టోత్తరతనామావే ఓం మహాశాస్త్రే నమ విశ్వశాస్త్రే ఓం నమోకశాస్త్రే నమ మహాబలాయ నమ ధర్మశాస్త్రే నమ వేదశాస్త్రే నమ ఓం కాళశాస్త్రే నమ మహోజపే నమ ఓం గణాధిపాయ నమ మంగపత వ్యాఘ్రపతయే నమ ఓం శ్యామాయ మణిక ॐ महाद्युताय नमः ॐ गणाध्यक्षाय नमः ॐ मग्रगण्याय नमः ॐ महागुणगणामयाय नमः ॐ ऋग्वेदरूपाय नमः ॐ नक्षत्राय नमः ॐ चन्द्ररूपाय नमः ॐ वराहकाय नमः ॐ दूर्वाय नमः ॐ महारूपाय नमः ॐ क्रूरतृष्णवे नमः ॐ अनामयाय नमः ॐ त्रिनेत्राय नमः ॐमुत्पलकाराय नमः ॐ कालान्तकाय नमः ॐ मणिकण्ठाय नमः ॐ वरदाधिपाय नमः ॐ दक्षमूषकाय नमः ॐ कल्हरकुसुमप्रियाय नमः ॐ मदनाय नमः ॐ माधवसुताय नमः ॐ मन्दारुकुसुमप्रियाय नमः ॐ मदालसाय नमः ॐ वीरसास्त्रे नमः ॐ महासर्पविभूषिताय नमः ॐ महासूराय नमः ॐ महाधीराय नमः महापापविनाशनाय नमः ॐ मसिहस्ताय नमः ॐ शरदाय नमः ॐ हालाहलधरसुताय नमः ॐ अग्निनयनाय नमः ॐ अर्जुनपतये नमः ॐ मनङ्गमदनातुराय नमः ॐ दुष्टग्रहाधिपाय नमः ॐ शस्त्रे नमः ॐ शिष्टरक्षदीक्षिताय नमः ॐ राजराजार्चिताय नमः ॐ राजशेखराय नमः ॐ राजसोत्तमाय नमः ॐ मञ्जुलेशाय नमः ॐ वररुचये नमः ॐ वरदाय नमः ॐ वायुवाहनाय नमः ॐ वज्राङ्गाय नमः ॐ विष्णुपुत्राय नमः ॐ खडगबाणय नमः ॐ बलोद्यताय नमः ॐ त्रिलोकज्ञानाय नमः ॐ मतिबलाय नमः ॐ कस्तूरीतिलकाञ्चिताय नमः ॐ पुष्कलाय नमः ॐ पूर्णधवलाय नमः ॐ पूर्णलेसाय नमः ॐ कृपालयाय नमः ॐ वनजातिपाय नमः ॐ पाशहस्ताय नमः ॐ भयापहाय नमः ॐ मकाररूपाय नमः ॐ पापग्नाय नमः ॐ पाषण्डरुधिरसाय नमः

ॐ वन्यधन्याय नमः ॐ सत्सन्तापविनाशनाय नमः ॐ व्याघ्रजन्मधराय नमः ॐ शूलिने नमः ॐ कृपाशयने नमः ॐ वेणुवदनाय नमः ॐ कम्बुकण्ठाय नमः ॐ कलरवाय नमः ॐ किरीटादिविभूषिताय नमः ॐ दूर्झटिने नमः ॐ वीरनलयाय नमः ॐ वीराय नमः ॐ वीरेन्द्रवन्दिताय नमः ॐ विश्वरूपाय नमः ॐ वीरपतये नमः ॐ विविदात्मदफलप्रदाय नमः ॐ महारूपाय नमः ॐ चतुर्बाहवे नमः ॐ परिपातविमोचनाय नमः नागकुण्डलधराय नमः ॐ किरीटाय नमः ॐ जटाधराय नमः ॐ नागालङ्कारसंयुक्ताय नमः ॐ नानारत्नविभूषिताय नमः ஓம் மணிகண்டாய நம